श्रीगुरुभ्यो नमः हरिः ॐ आगमार्थं तु देवानाङ्गमनार्थं तु रक्षतां घण्टारं नित्यं देवताः पाललाञ्छनम् एष रक्षो हरश्रीवान्तर्वासविनाशनः अनेन घण्टामभ्यर्थमानयेत्तां मनोहरं देहो देवालयः प्रोक्तो जीवो देवस्राशवः त्यजेतज्ञानमाल्यं सोऽहं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनैररचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसति स्तम्भैश्च हैमैषवैः दानैश्चामररत्नाजगचिते शोभाभिः मण्डितैः तत्राज्ञेतपि चित्रशङ्खसबलैः प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्डपयुधे वज्रैश्च सोपानकैः नानारत्नविरम्बितैश्च कलुषैरत्यन्तशोभावकं माणिक्योज्ज्वलदीपदीप्तिरजते लक्ष्मीविलासात्परं ध्यायेन्मण्टपमर्तनेषु कलुषैः एवमिदं साधकः मण्टपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वार्ष्णीर्वः धात्रैर्मविधात्रेर्वः दक्षिणद्वारे द्वार्ष्णीर्वः चण्डार्वः प्रचण्डार्वः पश्चिमद्वारे द्वार्ष्णीर्वः जजाजरवः उत्तरद्वारे द्वार्ष्णीर्वः शङ्खनिधजैर्वः पुष्पनिधजैर्वः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्माद्यशेषगुरुपारम्भयक्रमेण स्वगुरुपादाम्बुजं यावत्ता प्रणौमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः पूर्वो देवता आधारशक्तिकमलासनाय नमः। पृथ्वीत्वया धृता लोका देवीत्वं विष्णुनाधृता पञ्चधारयवान् देवी पवित्रं गुरुडासनं कूर्मासनाय नमः। अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्दुषभाद्रा तीक्ष्णतमष्टमहाकाया कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमर्हसे अपक्रामन्तु भूताद्या सर्वे ते भूमिपालकाः सर्वेषामविरोधेन ब्रह्मकर्मसमारभे। ॐ क्षं ब्रं ब्लं यं अस्त्राय फल ॐ गुरुभ्यो नमः। गङ्गणपतये नमः। दुर्गाजी नमः। क्षं क्षेत्रपालाय नमः। संसरस्वती नमः। पं परमात्मने नमः। प्रणवस्य परब्रह्मर्षिः दैवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम्। ओमापो ज्योतिरसोपदं ब्रह्मभोद्भवस्वरोम् ओं नमो नारायणाय। गंगाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्रीगंगे श्रीभागीरथी तच्छञ्जोरावृणीभय गातुं यज्ञाय गातुं यज्ञपतये स्वस्तिरस्मः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भयशतं छन्नोऽस्तु द्विपदे एषं चतुष्पदे। ओं शान्तिः शान्तिः शान्तिः। आत्मशरीरशुद्धिरस्तु। कलशार्चनं करिष्ये। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु। कलशदेवताभ्यो नमः। ध्यान आवाहनादि षोडशोपचार पूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खं निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषी भव क्षं अमृती भव शङ्खं चन्दार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुद्महे पद्मगर्भाय धीमहि तन्न शङ्खः प्रचोदयात् पाञ्चजन्यायुद्महे पद्मगर्भाय धीमहि तन्न शङ्खः प्रचोदयात् पाञ्चजन्यायुद्महे पद्मगर्भाय धीमहि तन्न शङ्खः प्रचोदयात् शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्ध्नस्त्रिः प्रोक्ष्य पूजोपकरणं सम्प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यसिन्तोजं भ्रापितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुधं दहेत्। आत्मने नमः। अन्तरात्मने परमात्मने नमः। गन्धपुष्पाक्षत धूपदीपनैवेद्य नमस्कारादरवोपचार पूजा समर्पयामि। भो दीपदेवीरूपस्त्वं कर्मसाक्षीः विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं शत्रो भव। दीपाधारयन्त्रा नमः। महालक्ष्मी नमः। षोडशोपचार पूजा समर्पयामि। करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ॐ हस्ते दूर्वाक्षरान् गृहीत्वा गणपतिं ध्यायेत्। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीरमुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीरसादनं श्रीविघ्नेश्वराय नमः। ॐ भूर्भुवस्वरों श्रीमन्महागणपतिम् आवाहयामि। आवाहितमहागणपतये नमः। सुमुखाय नमः। एकदन्ताय नमः। कपिलाय नमः। गजकर्णकाय नमः। लम्बोदराय नमः। विकटाय नमः। विघ्नराजाय नमः। गणाधिपाय नमः। धूम्रकेतवे नमः। गणाध्यक्षाय नमः। फालचन्द्राय नमः। गजाननाय नमः। महागणपतये नमः। द्वादशनामपूजां समर्पयामि। ध्यानं समर्पयामि। आवाहनं समर्पयामि। पाद्यं समर्पयामि। अर्घ्यं समर्पयामि। आचमनं समर्पयामि। स्नानं समर्पयामि। वस्त्रं समर्पयामि। उपवीतं समर्पयामि। आभरणं समर्पयामि। गन्धपुष्पाक्षतान् समर्पयामि। नमपूजां समर्पयामि।
धूपमाघ्रापयामि वनस्पतिरथोत्पन्नगन्धाढ्यो धूपोत्तमाघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साज्यन्द्रवर्तन्निधा योजितं मजा दीपं ग्रहाणदेवेश त्रैलोक्यतिमिरापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्सविता देवता तत्सवितुर्वरेण्यं भर्गोदेवस्नेमिः धियो यो नः प्रचोदयात् क्षममृती भव सत्यं द्वर्तेन परिषिञ्चामि महागणपतये नमः नैवेद्यार्थे इदं लाजकुडञ्जमहानैवेद्यं निवेदयामि तत्समृतमस्तु अमृतोपस्तनमसे स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरह्यतां देवदेवप्रथमानीयं समर्पयामि महागणपतये नमः समर्पित लाजगुडञ्जमहानैवेद्यं विसर्जयामि तृप्तिरस्तु कुम्भोदराय नमः तृप्तिरस्तु सकलाराधनैश्वर्चितमस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् क्षेत्रस्य पदिनावजगं हितेने विजनामसि रामश्वम्भोषजित्मासनो वृणादीर्षे क्षेत्रबालाय नमः वास्तोऽष्पदे प्रतिजानीष्यस्मान् स्वामेषो अरमेवो भवानः यत्त्वेमहे प्रतिजन्नो जुषस्व चन्न एधिद्विपदेशपदे मीवः वास्तोऽष्पदे विश्वारूपाण्यामिषन् सखा सुषेव एदिरः गणपतिक्षेत्रबालवास्तोऽष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भस्समवर्तनाग्ने भूतस्य दातपदरेक आसीत् सदाधारपृथिवीं जापुदेवाङ्कस्मै देवाय हविषा विधेम सुवर्णपुष्पदक्षिणां समर्पयामि ॐ सुमुखश्चीकरन्दश्च कपिलोकजगन्नकः लम्बोदरश्च विगडो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रोगजाननः द्वादशीतानिनामानि पठेषु विद्यारम्भे विवाहे प्रवेशे किमेतथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तये ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहर्षवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारिषष्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे शुक्लपक्षे अद्य सप्तम्यां तिथौ भानुवासरयुक्तायां शुभमानशुभयोगशुभकर्ण शुभतिथिशुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादयोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषण इदानीं तनमनुष्ये द्विजन्मविशेषं प्राप्तवतोः सुजातानाम्याः कुम्भराशौ जातायाः रन्नानाम्याः नामधेयस्य तुलाराशौ जातायाः मेदपनामधेयस्य महेन्द्रकुमार नामधेयस्य उत्तरानक्षत्रे जातस्य नागराजनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य मंजुलानाम्याः शुभनक्षत्रे शुभराशौ जातायाः हेमराजनामधेयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य तंचिक्राजनामधेयस्य स्वातिनक्षत्रे तुलाराशौ जातस्य प्रसन्नानाम्याः तुलाराशौ जातायाः अशोक हेगड़े नामधेयस्य मेषराशौ जातस्य उषा अमीन्नामधेयस्य मकरराशौ जातायाः शिल्पा नाम्याः तुलाराशौ जातायाः सन्तोषनामधेयस्य उत्तरानक्षत्रे कन्याराशौ जातस्य जयराजनामधेयस्य मकरराशौ जातस्य विजयश्रीनाम्याः तुलाराशौ जातायाः हेमावती नाम्याः कर्काटकराशौ जातायाः प्रज्वल नामधेयस्य उत्तरानक्षत्रे कन्याराशौ जातस्य लक्षित नामधेयस्य अश्विनीनक्षत्रे मेषराशौ जातस्य नवीनानामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य भवारी नाम्याः पूराषाढानक्षत्रे धनुराशौ जातस्य कोकिला
भारण्यनामधेयस्य मिथुनराशो जातस्य वृन्दानाम्न्याः मीनराशो जाता जाः हेमनाथनामधेयस्य हेमन्तनामधेयस्य कर्काटकराशो जातस्य श्वेतानाम्न्याः मेषराशो जातस्य जाता जाः मञ्जुलासन्तोषनामधेयस्य सिंहराशो जातस्य प्रख्यातनामधेयस्य कन्याराशो जातस्य चिन्नवीरेशनामधेयस्य मीनराशो जातस्य दिलीपकुमारनामधेयस्य मेषराशो जातस्य मौनेशनामधेयस्य सिंहराशो जातस्य अक्षयकुमारनामधेयस्य मेषराशो जातस्य राघवेन्द्रप्रसादनामधेयस्य कर्काटकराशो जातस्य बसवराजनामधेयस्य धनुराशो जातस्य शेषम्मानामधेयस्य धनुराशो जातस्य पुष्पानाम्न्याः मूलानक्षत्रे धनुराशो जाता जाः शिवराजनामधेयस्य आर्द्रानक्षत्रे मिथुनराशो जातस्य महेशनामधेयस्य मघानक्षत्रे सिंहराशो जातस्य मनोनामधेयस्य मिथुनराशो जातस्य वृन्दाकुलकर्णिनामधेयस्य वृश्चिकराशो जातस्य पुनीतनामधेयस्य कन्याराशो जातस्य रविनामधेयस्य मिथुनराशो जातस्य हर्षनामधेयस्य हरीशनामधेयस्य आर्द्रानक्षत्रे मिथुनराशो जातस्य कृष्णमूर्तिनामधेयस्य चित्तानक्षत्रे कन्याराशो जातस्य रामदासनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशो जातस्य श्रीदेवीनां याः विशाखानक्षत्रे वृश्चिकराशो जातस्य कुमारस्वामिनामधेयस्य मिथुनराशो जातस्य नितेशकुमारनामधेयस्य वृश्चिकराशो जातस्य ज्येष्ठानक्षत्रे हालाडिनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशो जातस्य सुब्रह्मण्यन्नामधेयस्य हस्तानक्षत्रे कन्याराशो जातस्य समरेन्द्रनाथनामधेयस्य पुष्यानक्षत्रे कर्काटकराशो जातस्य सर्वेषां सह कुटुम्बस्य क्षेमस्थैर्यवीर्य अभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद धान्यरोप्य परुस्तेज शूद्रप्रेष्यत्व अन्त्यहीनसख्य सुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुन भाषण क्षेत्रहरणादि आततायित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकरण निमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जागृतः सकृत्कृतानाम् अज्ञानतश्चाभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण सकल मंत्रतंत्र यंत्र औषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थं आध्यात्मिक आदिदैविक आदिभौतिक नव नवजनित तापत्रयनिवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशताजुष्टसिद्ध्यर्थं पुत्रपौत्र धनधान्य तेजो लक्ष्म्यादि सकल संपत्समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं
श्रीबसवेश्वरस्य सङ्कल्पितजीर्णोद्धारकार्यः निर्विघ्नेन परिमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रहपूर्णप्रसादसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्रमहाजागमः प्रायश्चित्तमङ्गलशिवाराधनं कर्म करिष्ये। इदानीं शिवाराधनं कर्म करिष्ये। निर्विघ्नेन परिमाप्त्यर्थं वेदोक्तगणपतिप्रार्थनं करिष्ये। ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो प्रातपरजय नमो गणपरजय नमः प्रमथपरजय नमस्ते स्वलम्बोदनाजीकरन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। गणपतये नमः प्रार्थनां समर्पयामि। ॐ नमो हिरण्यवाहवे सेतान्ये दिशां च वरते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वरते नमो नमः सस्मिञ्जराय त्रिशीपदे पथीनां पतये नमो नमो व्याधिनेन्द्राणां वरते नमो नमो हरिकेशायोपवीतिने पुष्टानां वरते नमो नमो भवस्य हेत्येजगतां वरते नमो नमो रुद्राजात्ताविने क्षेत्राणां वरते नमो नमः श्रोताजाहञ्चादिपदानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां वरते नमो नमो मन्त्रिणे बाणजारक्षाणां वरते नमो नमो भुवन्तये वारिवस्कृतायूषधीनां वरते नमो नमः उच्चैर्घोषाय क्रन्दजते पत्नीनां वरते नमो नमः नवीताय धावते सत्त्वानां वरते नमः। नमः सहमानाय व्याधिनीनां वरते नमो नमः शुभाय निषङ्गिणे स्तेनानां वरते नमो नमो निषङ्गिण इषुधिमते तस्कराणां वरते नमो नमो वञ्चते परिपञ्चते स्नायूनां वरते नमो नमो निचेतवे परिचराजारण्यानां वरते नमो नमः स्रकाभिभ्यो जिघागुंसद्भ्यो पुष्णतां वरते नमो नमो सुमद्भ्यो नक्तञ्जरद्भ्यः प्रकृन्तानां वरते नमो नमः उष्णीषिणे गिरिचराय कुरुञ्चानां वरते नमो नमः इषुमद्भ्यो तन्वाभिभ्यस्तवो नमो नमः आतन्तानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तवो नमो नमो स्यद्भ्यो विद्यद्भ्यस्तवो नमो नमः आसीनेभ्यश्चदानेभ्यस्तवो नमो नमः सुपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यस्तवो नमो नमः सभाभ्यः सभापतिभ्यस्तवो नमो नमो अश्वेभ्यो अश्वपतिभ्यस्तवो नमः नम आव्याधिनेभ्यो विद्धिभ्यस्तवो नमो नमः उगणाभ्यस्तगुंहतेभ्यश्च वो नमो नमो गच्छेभ्यो गच्छपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः संवारेभ्यश्च वो नमो नमः सञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्च निभ्यश्च वो नमो नमस्त्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्पगेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीषुष्टमाय च यशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेजातिराय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्जाय च वस्तुञ्जाय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च पकल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिहर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च नावधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च अभिन्ते च नमो ब्रह्मणे च परोथिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमर्षाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च श्रुतिमते च नमस्ते कृष्णे श्वेताय च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईर्ध्याय च रप्याय च नमो वात्याय च रेश्म्याय च नमो
वास्तव्याय च वास्तुवाय च नमस्तोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रेवसाय च दूरेवसाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे तमजो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च आद्याय च नमः शिष्याय च फेन्याय च नमः सिकत्याय च प्रबाह्याय च नम ईरिण्याय च प्रबध्याय च नमः शिंशिलाय च दक्षिणाय च नमः कपर्दिने च पुरस्तजे च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्याय च नमः पाकं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च औरप्याय च नमः ऊर्व्याय च सोम्याय च नमः पर्ण्याय च पर्णशद्याय च नमो वगुरमाणाय च भिक्षते च नमः आक्षिरते च प्रक्षिरते च नमो किरीकेभ्यो देवानागुंसजेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ॐ शान्तिः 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 ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषागुं सहस्रजोदनैव धन्वारिन्मसि ॐ भूर्भुवस्वरों साम्बसदाशिवरुद्रावः आवाहयामि आवाहित साम्बसदाशिवरुद्राज नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमञ्जम उतोत इषवे नमः नमस्ते अस्तुहन्वने बाहुभ्यां हृदये नमः यात ईशुः शिवतपाशिवं बभूव तेधनो शिवाचरव्या जातवतजातो रुद्रवडया याते रुद्रशिवा तनूरघोरापापकाशिनी तजानस्तनुभाषन्तमजा गिरिशन्ताभिषाकषैः यामिषं गिरिशन्तहस्ते विपर्षस्तमे शिवाङ्गिरित्रताङ्कुरुमाहिकुं सेः पुरुषं जगत् शिवेन उतसात्वाग्रीषाच्छापदामसि यथा नः सर्वमिद्यकरजक्ष्मकं सुमना असथ अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेकष्टसर्वाञ्भजन् सर्वाश्च जातु सान्यः असो यस्ताम्रो अरुण उत बभ्रस्वङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेड ईमहे असौ योपसत्पथनीलग्नीवो विलोहितः उतैनं गोपादर्शन्नदर्शन्नदहार्यः उतैनं विश्वाभूतार्धष्टोपडयादरः नमो अस्तु नीलग्रीवाज सहस्राक्षाय ईषुरे अथोजे अस्त्रत्वारोहन्तेभ्यो करन्नवः प्रमुञ्चधन्नतस्मभुभजोरार्त्मजोज्यां याश्चते हस्त इषवःपराता भगवोपा अवतत्यथनुस्त्वं सहस्राक्षरसेषुते निशीर्य शर्यानां मुखा शिवो नः स्मराभव विद्यं धनुः कपर्दिरो विशल्यो बाणवागुं उत अनेशन्मुस्तेषव आभुरस्य निषङ्गतिः याते हेतर्मेषुष्टमहस्ते बभूवेदनुः यास्मान् विश्वतस्त्वमयक्ष्मता परिभुजा नमस्ते अस्त्वाजिथाजानातराजधिष्टवे उभाभ्यामृते नमो बाहुभ्यान्तवधन्दने परिते धन्दनो हेतिरस्मान् मृणक्तो विश्वतः अथो य ईशुधिस्तपारे अस्मन्निधे हितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिण्यवाहवे सेनान्ये दिशां च व्रते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां व्रते नमो नमः मृत्युञ्जयाय शिशीमते पथीतां व्रते नमो नमो भक्षाय व्याधिनेन्दानां पतये नमो नमो हरिकेशायोपवीतने पृष्ठानां व्रते नमो नमो भवस्य हेत्यै जगतां व्रते नमो नमो रुद्राजाविने क्षेत्राणां व्रते नमो नमः सूताय हन्ताजवनानां पतये नमो नमो रोहिताय स्थपतये कक्षाणां व्रते नमो नमो मन्त्रिणे पाणिराज कक्षाणां व्रते नमो नमो भुवन्तदेवारिवस्कराय औषधीनां व्रते नमो नमः उच्चैर्घोषाय क्रन्दतरे भक्तीनां व्रते नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां व्रते नमो नमः ककुभाय निषङ्गिणे स्तेनानां व्रते नमो नमो निषङ्गिण इषुधिमते तस्कराणां व्रते नमो नमो वञ्चते परिवञ्चते स्ताजूनां व्रते नमो नमो निचैरवे परिचरायारण्यानां व्रते नमो नमः सकाभिभ्यो जिघागुं सुभ्यो मुष्टतां व्रते नमो नमो
सिमध्यो नक्तञ्जरध्वप्रगन्तानां प्रते नमो नमः उष्णीषणे गिरिचराजकलुञ्चानां प्रते नमो नमः इषुमध्यो तन्माभिभ्यस्तवो नमो नमः आदन्तानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तवो नमो नमोऽस्यद्भ्यो विद्यद्भ्यस्तवो नमो नमः आसीनेभ्यश्चरानेभ्यस्तवो नमो नमः सुपद्भ्यो जाग्रद्भ्यस्तवो नमो नमस्तिष्ठद्भ्यो दावद्भ्यस्तवो नमो नमः सभाभ्यस्तभावनिभ्यश्च वो नमो अश्वेभ्योऽष्टपदिभ्यस्तवो नमः नम आव्यासिनीभ्यो विविध्यन्तेभ्यस्तवो नमो नमः उगणाभ्यस्त्रंसेभ्यस्तवो नमो नमः वृक्षेभ्यो गृत्सपदिभ्यस्तवो नमो नमः व्रातेभ्यो व्रातपदिभ्यस्तवो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः महद्भ्याक्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यस्तवो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनादिभ्यस्तवो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमः सक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यस्तवो नमो नमः ईशोकरद्भ्यो धर्मकृद्भ्यस्तवो नमो नमः मृगजभ्यस्मनिभ्यश्च वो नमः श्वभ्यश्वपदिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विद्युत्तगैराय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शपिविष्टाय च नमो ईषुष्टमाय च शुभदे च नमो अख्रस्वाय च वामनाय च नमो बृहते च वृषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेचाजिनाय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्व्याय च वसुञ्जाय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आश्रुताय च नमः शूराय च वभिन्ते च नमो ब्रह्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गणे च श्रुतिमते च नमः श्रेक्ष्णे च वेतायुषणे च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च वत्थ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्याय च रुप्याय च नमो वात्याय च रेष्मिजाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः पतरणाय च उत्तरणाय च नमः आतार्याय च आद्याय च नमः शुष्काय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किंशिलाय च क्षरणाय च नमः कवर्धने च पुरस्तदे च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठ्याय च नमो हृदयाय च निवेष्ठ्याय च नमः पाकुंसव्याय च रजस्याय च नमः शुष्क्याय च हरस्याय च नमो लोप्याय च लोलप्याय च नमः ऊर्व्याय च ऊर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो बकुर्माणाय च विघ्नते च नमः आक्षिरते च प्रक्षिरते च नमो किरिकेभ्यो देवानागंहृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्नत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धस्वरे दरिद्रन्दीरलोषिता येषां पुरुषाणाम् येषां पशूनाम् अभैर्मा रोमो येषां किञ्चनाभूत याते रुद्रशिवातनो शिवा विश्वाह भेषति शिवा रुद्रस्य भेषति तजारो मृदीवसे इमागुं रुद्राय तपसे कवर्धने क्षतद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे च पुष्पदे विष्णुं पुष्टङ्ग्रामे अस्मिन्नदातुरं मृडानो रुद्रोतनो मेस्कृतिक्षतद्वीराय तमसा विधेमते यच्छञ्जयोष्टमरुणाजते पिता ततश्यामदवरुद्रप्रणीतौ मानो महान्तबुधमानो अर्भकं मान उक्षन्तबुधमान उक्षितं मानो वधेः पितर्मोदमातरं प्रजामानस्तवो रुद्ररीर्षः मानस्तोकेतनते मान आयुषमानो घोषमानो अश्वेषु रीर्षः वीरान्मानो रुद्रभावितो वधेर्हविष्पन्तो नमसा विधेमते आरात्ते गोघ्न उतपूरुषघ्ने क्षरद्वीराज सुन्दरस्मैते अस्तु रक्षा च नो अधिचदेव ब्रूह्यथा तनश्रमदच्छद्विरहाः स्तुभिश्रुतं गत्सञ्जुबानं
मृगन्नभीमुपहत्तमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवन्तु सेनाः परिणो रुद्रस्य हेतरपणक्तपरित्वेषस्तुन्मद्रघायोः अवस्थिरा भगवद्भस्तनुष्वमेढ्यस्तोकाय तनजाय व्रजा मीढुष्टव शिवतम शिवो न स्वना भव परमे वृक्ष आयुधं विधाय कृत्रिमसार आचरपिनाकं बिभ्रदागहि विकिरिदविलोहितनमस्तेऽस्तु भगवः यास्ते सहस्रगं हेतजोऽन्यमस्तन्निवपन्तुताः सहस्राणि सहस्रधा बाहुभवस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राणि भूम्यां तेषागुं सहस्रजोदनैव धन्वारिमसि अस्मिन् महच्चरणभेऽन्तरिक्षे भवाधि नीलग्रीवाशितिकण्ठा अश्रुवाधाक्षमादराः नीलग्रीवाशितिकण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षेषु स्पञ्जरा नीलग्रीवाविलोहिताः ये भूतारावतिवरजो विशिखासक्कवर्जिनः ये अन्नेषु विविध्यन्ति पात्रेषु विरोजनान् ये पथां पतिरक्षरैलपदायुविदः ये तीर्थानि प्रचरन्ति ऋगावन्तोरिषङ्गिणः य एतावन्तश्च भोजागुंसश्च दिशो रुद्राविदस्थिरे तेषागुं सहस्रजोजनैव धन्वाचिमसि नमो रुद्रेभ्यो जय पृथिव्याञ्जेऽन्तरिक्षे ये दिविजेषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदीतेर्दशोदीतेर्दशोर्ध्वास्तेभ्यो नमस्ते नो व्रजन्तेजं विष्णो यस्तनोद्वेष्टिनं भोजम्भेर्धामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमजितं पाशामृत्योमर्त्याजहन्तवे तान् यज्ञस्य माजनासर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि सदाशिवो ॐ शान्ति शान्ति शान्तिः महाभिषेकस्नानं समर्पयामि युवं वस्त्राणि विवसावधाथे युवपृच्छिद्रामन्त्वोसर्गाः अवातिरतमृतानि विश्वार्देन मित्रावरुणासचेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सारं पुरस्तात् आजुष्यमग्रं पतिमिञ्च शुभ्रं यज्ञोपवीतं परमस्तुतेरः यज्ञोपवीतार्थे पुष्पाक्षरां समर्पयामि श्रीगन्धद्वारान्वरादृशानित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानान्तामिह वेश्यं गन्धान्धारजामि अर्चित प्रार्चित प्रजमेधासो अर्चनार्चन्दपत्रिका उदपर्णधृष्णश्चता अक्षतान् समर्पयामि आचनेत प्राणिदूर्वारोहन्त पुष्पणेः हृदाष्टपुण्डरीकाठमुद्रस्य ग्रहा इमे पुष्पाणि च समर्पयामि नामपूजां करिष्ये ॐ वामाजी नमः ज्येष्ठाजी नमः रौद्री नमः काल्ये नमः कलविकलन्ये नमः बलविकलन्ये नमः बलप्रमथन्ये नमः मनोन्मन्ये नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं त्वामद्य परमेश्वर अरण्यामिव हव्यासं मूर्त्यावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधसवाहन सपरिवार सर्वालङ्कारभूषितश्री साम्सदाशिवोत्तरे नमः ॐ भूर्भुवस्वरोम् आवाहयामि आवाहितो भव समस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव अमृतीकृणो भव व्याप्तो भव प्रसन्नवरदो भव क्षमस्वा सान्निध्यं कुरु ॐ तत्पुरुषायुद्भे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेवर्षिः पङ्क्तिश्छन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिः कुठारं मृगभजवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसितनिलयो व्याघ्रतन्मात्तवासाः जेजो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः त्रिरक्षः कोटिरकोटिघटिततुहिनरोच्चिष्कलोत्तुङ्गमौलिः लं पृथिव्यात्मने नमः गन्धं ज्ञप्यामि आकाशात्मने नमः पुष्पं ज्ञप्यामि वायुवात्मने नमः धूमं ज्ञप्यामि क्षमभृतात्मने नमः नैवेद्यं ज्ञप्यामि संसोमात्मने नमः ताम्बूलं समर्पयामि गन्धानि पञ्चोपचारि सम्पूज्य सकलाराधनैस्वर्चितमस्तु द्वादशनापूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीं समर्पयामि स्नानं वस्त्रं धूपमाघ्रापयामि महागणाधीश्वराय नमः साम्बसदाशिवरुद्राय नमः धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्नेयसर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साज्यं त्रिवर्तसंयुक्तं वन्धितायो
प्रयोजितं मया दीपं ग्रहाण देवेशा त्रैलोक्यविरावः उद्दीप्यस्फुरातवेदोऽभ्यन्तरमम वशोगश्चमह्यमावः जीवनं च दिशो दिशा दीपं दर्शयामि नैवेद्यार्थे ॐ विश्वामित्र ऋषिः गायत्री छन्दस्सविता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् अमृती भव सत्यं तत्तेन परिषिञ्चामि महागणाधीश्वराय नमः साम्बसदाशिवरुद्राय नमः नैवेद्यार्थेदं नारिकेलखण्डं च लाजगुडं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्रवै स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरक्ष्यतां मध्ये मध्ये अमृतपानीयं समर्पयामि साम्बसदाशिवरुद्राय नमः महागणाधीश्वराय नमः समर्पितनालिकेलखण्डं च लाजगुडं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु ॐ अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने विनियोगः ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः सर्वविघ्नाय नमो सर्वविघ्नाय नमो नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो ब्रह्मणाय नमः घोरेभ्यो घोरेभ्यो घोरेभ्यः घोरेभ्यो अत्रुद्ररूपेभ्यः महागणाधीश्वराय नमः वेदोक्तकर्पूरमङ्गलनीराजनदीपं दर्शयामि रक्षान्धारयामि ॐ गणानान्त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः राजाधिराजाय प्रसह्यसाहिने नमो भजं वै श्रवणाय कुर्महे समे कामाङ्कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्यानन्तराय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्ति सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जगति यो वेदादोस्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतले तस्य यः परः स महेश्वरः साम्बसदाशिवरुद्राय नमः महागणाधीश्वराय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि धर्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकृत्मात्मा पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजां समर्पयामि
प्रसन्नार्घ्यं समर्पयामि। यस्य स्मृत्याजनामोक्त्या पूजा यज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम्। इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणा स्ताभ्यां पद्भ्यामुदरेण शिष्टा यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवायेति समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेजमारोग्यं देहि मे परमेश्वर। ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था मदानिषगं सृषद्विश्वे देवासु उक्तवाचः पृथिवीमातं मामाहिकं सेर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुपदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।